श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे नवमोऽध्यायः। ॐ श्रीपरमात्मने नमः। ब्रह्मोवाच, ज्ञातोऽसि मेऽद्य सुचिरान्ननु देहभाजां, न ज्ञायते भगवतो गतिरित्यवद्यम्। नान्यत्वदस्ति भगवन्नपि तन्न शुद्धम्, मायागुणव्यतिकराद्य दुरुर्विभासि। रूपं तदेदवबोधरसोदयेन शश्वन्निवृत्ततमस सदनुग्रहाय, आदौ गृहीतमवस्तारशतैकबीजम्, यन्नाभिपद्मभवनादहमाविरासम्। नातः परं परम यद् भगवतः स्वरूपमानन्दमात्रम विकल्पमविद्धवर्चः। पश्यामि विश्वसृजमेकमविश्वमात्मन्, भूतेन्द्रियात्मकमदस्य उपाश्रितोऽस्मि। यद्वा इदं भुवनमङ्गलमङ्गलाय ध्याने स्मनो दर्शितं त उपासकानां, तस्मै नमो भगवते नुविधेम तुभ्यं। यो नादृतो नरकभाग्भिरसत्रसङ्गैः, ये तु त्वदीयचरणाम्बुजकोशगन्धम् जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतम्। भक्त्या गृहीतचरणः परया च तेषाम्, नापैषिनाथ हृदयाम्बुरुहात् स्वपुंसाम्। तावद्भयं द्रविणगेहसुरुन्निमित्तम्, शोकस्पृहा परिभवो विपुलश्च लोभः। तावन्ममेत्य सदवग्रह आर्तिमूलम्, यावन्नतेऽङ्घ्रिमभयं प्रवृणीत लोकः। दैवेन ते हत धियो भवतः प्रसङ्गात्, सर्वाशुभोपशमनाद्विमुखेन्द्रियाये कुर्वन्ति कामसुखलेशलवायनीना। लोभाभिभूतमनसो कुशलानि शश्वत्, क्षुत्रुत्रिधातुभिरिमा मुहुरर्ध्यमानाः। शीतोष्णवातवर्षैरितरेतराश्च, कामाग्निना च्युतरुषा च सुदुर्भरेण। सम्पश्यतो मन उरुक्रमसीदते मे, यावत् पृथक् त्वमिदमात्मन इन्द्रियार्थ। मायाबलं भगवतो जन ईश पश्येत्, तावन्न संसृतिरसौ प्रतिसङ्क्रमेत। व्यर्थापि दुःखनिवहं वहति क्रियार्था, अव्ययापृतार्थकरणानिशि निश्ययाना। नानामनोरथधिया क्षणभग्ननिद्राः, दैवाहतार्थरचना ऋषयोऽपि देव। युष्मत्प्रसङ्गविमुखा इह संसरन्ति, त्वं भावभुयोगपरिभावित हृत्सरोज। आसे श्रुता पुनः आसे श्रुते क्षितपथो ननु नाथ पुंसाम्, यद्यद्धियात उरुगाय विभावयन्ति। तद्दद्वपुः प्रणयसे सदनुग्रहाय, नातिप्रसीदति यत्तथोपचितोपचारैराराधित
सुरगणैर्हृदि बद्धकामैः। यत्सर्वभूतदयया सदलभ्ययैको नानाजनेष्वहितसुहृदन्तरात्मा पुंसां मतो विविधकर्मभिरध्वराद्यैर्दानेन चोग्रतपसा व्रतचर्यया च आराधनं भगवतस्तव सत्क्रियार्थो धर्मोऽर्पितः कर्हि चिद्ध्रियते न यत्र शश्वत्स्वरूपमः सैव निपीतभेद मोहाय बोधधिषणाय नमः परस्मै विश्वोद्भवस्थितिलयेषु निमित्त लीलारासाय ते नम इदं चक्रुमेश्वराय यस्यावतारगुणकर्म विडम्बनानि नामानि येषु विगमे विवशा वृणन्ति तेनैकजन्मशमलं सहसैव हित्वा संयान्त्यपावृतमृतं तमजं प्रपद्ये यो वा अहं च गिरिशश्च विभुस्वयं च स्थित्युद्भवप्रलय हेतव आत्ममूलम् भित्त्वा त्रिपाद्वद्भुत एक उरु प्ररोह तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्म निरतः कुशले प्रमत्तः कर्मण्ययं त्वदुदिते भवदर्चने स्वे यस्तावदस्य बलवानिह जीविताशाम् यद्यच्छिनत्यनिमिषाय नमोऽस्तु तस्मै यस्माद्विभेम्यहमपि द्विपरार्धधिष्ण्यो मध्यासित सकललोकनमस्कृतं यत् ते पे तपो बहुसवो वरुरुत्समानोऽस्तस्मै नमो भगवते धिमखाय तुभ्यम् तिर्यं मनुष्य विबुधादिषु जीवयोनीष्वात्मेच्छयात्मकृतसेतु परीप्सयाः रेमे निरस्तरतिरप्यवरुद्धदेहस्तस्मै नमो भगवते पुरुषोत्तमाय यो विद्ययानुपहतोऽपि दशार्धवृत्त्या निद्रामुवाह जठरीकृतलोकयात्रः अन्तर्जले हि कशिपुस्पर्शानुकूलाम् भीमोर्मिमालिनि जनस्य सुखं विवृण्वन् यन्नाभिपद्मभवनादहमास्य मीडड्य लोकत्रयोपकरणो यदनुग्रहेण तस्मै नमस्त उदरस्थभवाय योगो निद्रावसानविकसन्नलिने क्षणाय सोऽयं समस्तजगतां सुहृदेक आत्मा सत्त्वेन यन्मृडयते भगवान् भगेन तेनैव मे दृशमनुस्पृशताद्यथाहं स्रक्ष्यामि पूर्ववदिदं प्रणतप्रियोऽसौ एष प्रपन्नवरदो रमयात्मशक्त्या यद्यत्करिष्यति गृहीतगुणावतारः तस्मिन् स्वविक्रममिदं सृजतोऽपि चेतो युञ्जीतकर्मशमलं च तथा विजह्याम् नाभिर्हृदादिह सतोऽम्भसि यस्य पुंसो विज्ञानशक्तिरहमासमनन्तशक्तेः रूपं विचित्रमिदमस्य विवृण्वतो मे
मारीरिशिष्टनिगमस्य गिरां विसर्गः सोऽसावदभ्रकरुणो भगवान् विवृद्धः प्रेमस्मितेन नयनाम्बुरुहं विजृम्भन् उत्थाय विश्वविजयाय च नो विषादम् माध्व्या गिरापनयतात पुरुषः पुराणः मैत्रेय उवाच स्वसंभवं निशाम्यैवं तपो विद्यासमाधिभिः यावन्मनोवचः स्तुत्वा विररामसखिन्नवत् अथाभिप्रेतमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्णचेतसं तेन कल्पव्यतिकराम्भसा लोकसंस्थानविज्ञान आत्मनः परिखिद्यतः तमाहागाधया वाचा कश्मलं शमयन्निव श्रीभगवानुवाच मा वेदगर्भगास्तन्द्रीं सर्ग उद्यममावह तन्मया पादितं ह्यग्रे यन्मां प्रार्थयते भवान् भूयस्त्वं तप आतिष्ठ विद्यां चैव मदाश्रयाम् ताभ्यामन्तर्हृदि ब्रह्मन् लोकान् द्रक्षस्य पावृतान् तत आत्मनि लोके च भक्तियुक्तः समाहितः द्रष्टासि मां ततं ब्रह्मन् मयि लोकांस्त्वमात्मनः यदा तु सर्वभूतेषु दारुष्वग्निमिव स्थितं प्रतिचक्षीत मां लोको जह्यात्तर्ह्येव कश्मलम् यदा रहितमात्मानं भूतेन्द्रियगुणाशयैः स्वरूपेण मयोपेतं पश्यन् स्वाराज्यमृच्छति नानाकर्मवितानेन प्रजा बह्वीः शुश्रुक्षतः नात्मा वसीदत्यस्मिंस्ते वर्षीयान्मदनुग्रहः ऋषिमाद्यं न बध्नाति पापीयंस्त्वां रजोगुणः यन्मनोमयि निर्बद्धम् प्रजा संसृजतोऽपि ते ज्ञातोऽहं भवता त्वद्य दुर्विज्ञेयोऽपि देहिनाम् यन्मां त्वं मन्यसे युक्तं भूतेन्द्रियगुणात्मभिः तुभ्यं मद्विचिकित्सायामात्मा मे दर्शितो बहिः नालेन सलिले मूलं पुष्करस्य विचिन्वतः यच्च कर्थाङ्गमत्स्तोत्रम् मत्कथाभ्युदयाङ्कितम् यद्वा तपसि ते निष्ठा स एष मदनुग्रहः प्रीतोऽहमस्तु भद्रन्ते लोकानां विजयेच्छया यदस्तौ शीर्गुणमयं निर्गुणं मानुवर्णयन् य एतेन पुमानित्यम् स्तुत्वा स्तोत्रेण मां भजेत् तस्याशु सम्प्रसीदेयं सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैर्दानैर्योगसमाधिना राद्धं निःश्रेयसं पुंसां मत्प्रीतिस्तत्त्वमिन मतम् अहमात्मात्मनां धातः प्रेष्ठः सन्न प्रेयसामपि सर्ववेदमयेनेद
मात्मनात्मात्मयोनिना प्रजासृज यथा पूर्वम् याश्च मय्यनुशेरते। मैत्रेय उवाच तस्मा एवं जगत्स्रष्ट्रे प्रधानपुरुषेश्वरः व्यजेदं स्वेन रूपेण कञ्जनाभस्तिरोदधे। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे नवमोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरये नमः हरये नमः हरये नमः।